ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ एकदन्ताय च विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। नारायणाय च विद्महे वासुदेवाय धीमहि तन्नो विष्णुः तं तत्पुरुषाय च विद्महे स्रक्षाय महादेवाय तन्नो रुद्रं दासथाय च विद्महे सीतावल्लभाय तन्नो रामचन्द्रं देवकीनन्दाय च विद्महे वासुदेवाय तन्नो कृष्णं कात्यायने च विद्महे कन्याकुमारी तन्नो दुर्गा विद्महे महादेव्यै च विद्महे विष्णुपत्नी तन्नो लक्ष्मी प्रचोदयात्। ॐ वाग्देव्यै च विद्महे कामराजाय तन्नो देवी प्रचोदयात्। ॐ सर्वसम्मोहिन्यै च विद्महे विश्वजने तन्नो सरस्वती। ॐ गुरुदेवाय च विद्महे प्रब्राह्मणे तन्नो गुरु प्रचोदयात्। ॐ भास्कराय च विद्महे महादेवाय तन्नो आदित्य प्रचोदयात्। ॐ गं गणपताय नमः। गणानां तो गणपतिं भावे कविं कविनां सर्वस्तं यशराजं रामं रामस्पद आनो शृण्वन्ति साधनो। ॐ महागणाधिपताय नमः। शुक्लाम्बरधरं देवं शशिवरं चतुर्भुजं प्रसन्नवदं ध्यायेत सर्वविघ्नोपशान्ताय। ॐ नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः। नमस्ते रुद्ररूपाय करिरूपाय ते नमः। विश्वरूपो स्वरूपाय नमस्ते ब्रह्मचारिणि भक्तप्रियाय देवाय नमस्तुभ्यं विनायकं सिद्धिबुद्धिसहिताय महागणपतये नमः। प्रणम्य श्रीशादेवं गौरीपुत्रं विनायकं भक्तवासमेश्वर नित्य आयुः कामार्सिद्धे। ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सन्ताकारं भुजेशनं पद्मनाभं सुरेशं विश्वाधारं गगनतेजं मेघवर्णं शिवाङ्गं लक्ष्मीकान्तं कौलिनं वन्दे विष्णुभावं सर्वलोकैकनाथं गणानाथ शुभ्रबृहस्पतिं पञ्चेतां वेदवाणी प्रतिविनायकं गुरुभानुं वर्मा विष्णुं शाश्वती प्रणमयं सर्वकार्यार्थसिद्धि अभिसिद्धार्थ सिद्धार्थ यः सुरासुरे सर्वविघ्नहर तस्मै गणाधिपताय गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वर गुरु साक्षात् पारब्रह्म तस्मै श्री गुरुवे नमः। ॐ ध्यानमूलं गुरुर्मतिं पूजामूलं गुरुर्पदं मन्त्रमूलं गुरुर्वाक्यं मोक्षमूलं गुरुकृपा अखण्डमण्डलकारं व्याप्तं येन चराचर तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमो नमः। ॐ नमः शिवाय। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव कर्पूर गौरव करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदये वन्दे भवं भवानी सजनं श्रीगुरुभ्यो नमः। हरि ओं शम्भवे नमः। ॐ नमो भगवते वासुदेवाय नमस्ते अस्तु भगवान् श्रीराय महादेवाय त्र्यम्बकाय त्रिपादकात्रि कालानि काला कालानि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमान् महादेव ॐ नमो प्रार्थयामि पाहि सदाशिवो। ॐ नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। मन्दाकिनी सलिल चन्दन चर्चितानन्देश्वरनाथं महेश्वराय मन्दारकुसुमकुसुमिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरीपदनाथवृन्द सूर्याय लक्ष्यधरनाशकाय नीलकण्ठाय विश्वदाय तस्मै शिकाराय नमः शिवाय। वशिष्ठ कम्बोध भगवत मारे मन्दिर देवार्चित शेखराय चन्द्राकर वैश्वानरलोचनाय तस्मै ओकाराय नमः शिवाय। यज्ञस्वरूपाय जडाधराय विनाशकाय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै एकाराय नमः शिवाय। पञ्चाशरं पुण्यं यः पठ्य शिवं शिवलोकमावाप्नोति शिवेन सह मोदते। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ महालक्ष्मी नमस्तेस्तु महामाय श्रीपीठे सुरपीठे शङ्खचक्र गदाहस्ते महालक्ष्मी नमस्ते। ओं सिद्धि बुद्धि प्रदे देवी भक्ति मुक्ति प्रदायिनी ओम महालक्ष्मी नमो नमो। या देवी सर्वभूतेषु शैलपुत्री रूपेण स्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण स्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चन्द्रघण्टा रूपेण स्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कुष्माण्डा रूपेण स्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्कन्दमाता रूपेण स्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कात्यायनी रूपेण स्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कालरात्रि रूपेण स्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु महागौरी रूपेण स्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु सिद्धिधात्री रूपेण स्थिता नमस्तस्यै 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 नमः। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्ते। जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गाक्षमा शिवा धात्री स्वाहा स्वधा नमस्तुते। या देवी स्तुत्ते नित्यं विविधैर्वेदप्रागिशाय वस्तुज्याग्रे प्रसरास्वतीं सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्या आरम्भं करिष्यामि सिद्धिर्भवतु मे सदा। या कुन्देन तुषारहारधवला शुभ्रवस्त्रावृता या वीणा वृदण्डमण्डितकरा श्वेतपद्मासना या ब्रह्माच्युत शंकर प्रभृति हृदय सदा वन्दिता समां पातु सरस्वती भगवती निशेष जड्यापा कायेन वाचा मनसेन्द्रियैर्वा बुद्धिर्नाकृति सेवा करोमि यत् सकलं परस्मै नारायणेति समर्पयामि। मुखं करोति वाचालं पङ्गुं लङ्घयति कृपातमं वन्दे परमानन्दं माधवं। ॐ नमो भगवते वासुदेवाय। श्रीकृष्ण गोविन्द हरे मुरारे नाथ नारायण वासुदेव। ॐ एम वर्मा प्रणयन रुद्रमत्वस्मिन् दिव्यस्तवे हृदयसाङ्ग पदपमुपनिषदैर गारन्तीयं सामलः ध्यानावस्थित गतेन मनसा पश्यन्तीयं योगिने शान्तं नवीन्दु सुरासुरगणा देवाय तस्मै नमः। नारायण नमस्ते च नरं देवी सरस्वती व्यासं तज्जयमित्राय नमः। समस्तभूतनाम आदि भूताय भूताधिकारो कृपा विष्णवे प्रभव वैष्णवे। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विदुषाय। शान्ति शान्ति शान्ति। ॐ सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामय, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। शान्तिः शान्तिः। ॐ भद्रं कर्णेभ्यः श्रीयां देवा भद्रं पश्चिमा आचीभिर्यजत्रा स्थिरैरङ्गैस्तुष्पाष्पदिभ्यो देवहितमेधायोऽहं शान्तिः शान्तिः। ॐ शं नो मित्रः शं वरुणः शं नो भवतिर्मा शं नो इन्द्रो बृहस्पति शं नो विष्णुरुरुकर्म। ॐ नमो वरुणस्तिवाय त्वमेव प्रत्यक्षं ब्रह्मामि त्वमेव प्रत्यक्षं परं वदिष्यामि गीतं वदिष्यामि सत्यं वदिष्यामि तन्मामतु तद्भक्तामतु मामतु। शान्तिः शान्तिः शान्तिः। ॐ सर्वेषां स्वस्तिर्भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां मङ्गलं भवतु। शान्तिः शान्तिः। ॐ वाङ् मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविराविरं यदि वेदस्य माडितः श्रुतं मया प्राशयामि अधीतेन अहोरात्रं ददामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तानवतु मामवतु। शान्तिः शान्तिः शान्तिः। ॐ स्वस्ति नो इन्द्रो वृद्धो सर्वः स्वस्ति नः पुखा विश्ववेदाः स्वस्ति नस्ताक्ष्योररिष्टनेम्यः स्वस्ति नो बृहस्पतिर्दधातु। शान्तिः शान्तिः शान्तिः। ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापं शान्तिः रोखदय शान्तिः वनस्पते शान्तिः विश्वदेवा शान्तिः वरं शान्तिः सर्वं शान्तिः शान्तिरेव सामा शान्तिरेव। शान्तिः शान्तिः शान्तिः। ॐ कृष्णाय वासुदेवाय हरे प्रणतकृष्णासाय गोविन्दाय नमो नमः। तमेव माता च पिता तमेव त्वमेव बन्धुश्च सखा तमेव त्वमेव विद्याशरणं तमेव त्वमेव सर्वं मम देव देव। नारी नो देव शङ्खचक्र गदाधर अक्षय पुण्डरीकाक्षे पितृमत्स्य प्रदो भव। मम अष्टाविंशानि शिवानि सर्वाणि सहयोगं प्रपदे क्षमं क्षमं योगञ्च नमो अहोरात्र भयमर्थं प्राणस्वेदं वशे सर्वं त्रिदिवि एत प्रतिष्ठितं मातेव पुत्रानर्चस्व शिष्यप्रकाश विधेयते। ॐ लये सम्बोधयत चित्तं विशितं समयत पुनः सक्षाय मिजानीयत समो प्राप्तं चालत। ॐ अहं विश्वानुरपत प्राणिनं देवमस्त प्राणापन संयुक्त पञ्चानं चतुर्ं वैनिकानि च पापानि जन्मान्तरितानि तानि तानि विहाय प्रदक्षिणा पदे पदे यदक्षरपदभ्रष्टं मात्राहीनं यद्ववेद तत्सर्वं देव नारायण शिवं शिवकं शान्तं शिवात्मानं शिवमार्पणं प्रणतोऽस्मि सदाशिवं करारविन्दन पदारविन्दं मुखारविन्दं विजयन्तं वटस्य पतस्य पटयं बालं मुकुन्दं महिषानि काकुनित सुपोतं सुवच्चं त्वां दर्शनं यच्छास्त्रचिन्तं पुरीहि तन्निश्चितं सारि मां त्वां अपराधसहस्राणि क्रियन्ते सारिं दासं मां मत्त क्षमस्य परमेश्वरं सत्यं वद धर्मं चर स्वाध्यायान् प्रवद धर्मान् प्रवद कुशलान् प्रवद भूतेन स्वाध्याय प्रवचनाभ्यन प्रवचन। ॐ नमो भगवते महासुदर्शन वासुदेवाय धन्वन्तराय अमृतप्रथस्ताय सर्वभय विनाशाय सर्वरोगनिवारणाय त्रैलोक्यपतये त्रैलोक्यनित्याय श्रीमान श्री धन्वन्तरी श्री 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 अष्टचक्र नारायणाय स्वाहा। ॐ नमो भगवते वासुदेवाय। ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलार्जुन मङ्गलं वंश मङ्गलं मङ्गलं पारिनाथ मङ्गलार्जुन सर्वदा सुरकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय पुनर्विजननं पुनर्विजननं यः संसारे भवति कृपास्परे पायि। ॐ नमः सर्वहिताय जगदाधार हृदय शास्त्रमिनां पुनः प्रयत्नमय कृतम्। ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षे मङ्गलाय तनुरे मङ्गलं भगवान् शम्भो मङ्गलं वृषभध्वज मङ्गलं पार्वतीनाथो मङ्गलाय तनोहरं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् ईशां हृदयस्थो भगवान् मङ्गलाय तनोहरि। अत आवाहनं न जानामि न जानामि तस्मात् कारुण्यभाविनि क्षमस्य नास्ति तस्मात् कारुण्य रथस्म। ॐ कर्षणकृतं वाक्यायेजं सर्वं नैजं मनसं अपराधं विहितं भीतं मा सर्वं यतिस्मय जय जय गुणावधि श्रीमहादेवं कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुः कर्मात्ति सङ्गोस्त्वां यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदा पुनः परित्राणाय न साधना विनाशाय च दुष्टं धर्मसतमनाथाय सम्भवामि युगे युगे। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेन संस्मरामि। ॐ ऐं ह्रीं क्लीं चामुण्डाय विचे ॐ ऐं ह्रीं क्लीं चामुण्डाय विचे ॐ ऐं ह्रीं क्लीं चामुण्डाय विचे। जय दुर्वाणी जय महाकाली जय महालक्ष्मी जय महासरस्वती। ॐ श्री गुरु चरण सरोज रज निज मन मुकुर सुधारि वरदहु रघुवर विमल जस जोधाय कुफलचारि बुद्धिहीन तनु जानिकी सुमिरो पवन कुमार बल बुद्धि विद्या देहु मोहे हरो कलेश विकार। जय हनुमान ज्ञान गुण सागर जय कपीश तिहु लोक उजागर रामदूत अतुलित बल धाम अंजनी पुत्र पवन सुत नाम महावीर विक्रम बजरंगी कुमति निवार सुमति के संग कंचन वरन विराज सुवेशा कानन कुंडल कुंचित केसा हाथ वज्र और ध्वजा विराजे कांधे मूज जनेऊ सारे शंकर सुवन केसरी नंदन तेज प्रताप महाजगवंदन विद्यावान गुणी अति चातुर राम काज करबे को प्रभु चरित्र सुनिवे को रसिया। राम लखन सीता मन विषया सूक्ष्म रूप धरि सिय दिखावा विकट रूप धरि लंक जरावा भीम रूप धरि असुर समारे रामचंद्र के काज समारे लाय सजीवन लखन जियाय श्री रघुवीर हर शिव लाय रघुपति कीन्ही बहुत बड़ाई तुम मम प्रिय भरत सम भाई। शशि तुम्हारो जस गावे अस कहीं श्रीपति कंठ लगावे सनकादिक ब्रह्मादि में नारद सारद जम कुबेर दिग्पाल जाते कवि कबीर कहीं साके कांते तुम उपकार सुग्रीव भई किन्ना राम मिलाय राजपति जान तुमरो मंत्र विभीषण मान लंकेश्वर भई सब जान जुग सहस्त्र जोजन पर भानु लील्यो ताहि मधुर फल जानु प्रभु मुद्रिका मेलि मुख माहि जलोद लागे असर नाहि दुर्गम काज जगत के जेते सुगम अनुग्रह तुमरे देते राम द्वारे तुम रखवारे हो तुम आज्ञा बिन पैसारे सब सुख लाही तुम्हारी शरण तुम रक्षे काहू रन आपन ते समारो आपे तीनों लोक हाकते कापे भूत पिशाच निकट नहीं आवे महावीर जब नाम नाशे रोग हरे सब पीरा जपत निरंतर हनुमत वीरा संकट ते हनुमान छुड़ावे अनुगम वचन ध्यान जो लावे सब पर राम तपस्वी राजा तिनके का सकल तुम साजा और मनोरथ जो कोई लावे सोई अमित जीवन फल पावे सारो जो प्रताप तुम्हारे हे प्रसिद्ध जगत विजयार साधु संत की तुम रघुवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नव निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पास सदा रहो रघुपति के दास तुमरो भजन राम को पावे जन्म जन्म के दुख बिसरावे अंत काल रघुबर पुर जाई जहाँ जन्म हरि भक्त गाय और देवता चित्तन धरे हनुमत सही सब सुरे संकट कटे मिथि सब विराजो सुमेरे हनुमत बलवीरा जय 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 हनुमान गोसाई कृपा करो गुरुदेव के नाई जो सतबार पाठ करो कोई छूटे बंदी महासुख जो यह पढ़े हनुमान चालीसा होई सिद्धि साखी गौरी सा तुलसीदास सदा हरि चेरा कीजे नाथ हृदय में डेरा कीजे नाथ हृदय में डेरा पवन तनय संकट हरन मंगल मूर्ति राम लखन सीता से हृदय बसहु सुरभूप। ओम नमो भगवते वासुदेवाय। ओम भास्कराय च विद्महे महाधुतिग्राय तन्नो आदित्य प्रचोदयात्। ओम राम ह्रीं रोम स सूर्याय नमः जपाकुसुम संकाशं काश्यपेयमादिं तमो ह्रीं सर्वपापाङ्गं प्रणतोऽस्मि देवाक्रम। ओम मित्राय नमः रवये नमः सूर्याय नमः भानवे नमः खगाय नमः कृष्णाय नमः हिरण्यगर्भाय नमः ऋचाय नमः आदित्याय नमः सावित्राय नमः अर्काय नमः भास्कराय नमः। ओम घृणी सूर्याय नमः घृणी सूर्याय नमः घृणी सूर्याय नमः। ओम शंशनय नमः शंशनय नमः शंशनय नमः शंशनिच्चराय नमः शंशनिच्चराय नमः शंशनिच्चराय नमः। ओम नीलाञ्जना समाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ओम ब्रह्मा मुरारी स्त्रीप्रान्तकारी भानु शशिवमिषितबुधश्च गुरुश्च शुक्रशनिराहुकेतव कुर्वन्तु सर्वे मम शुभप्रभातं मम सर्वग्रह शान्तिमस्तु। ओम कराग्रे वसति लक्ष्मी करमध्ये सरस्वती करमुदे तु गोविन्द करमुदे तु गोविन्द प्रभाते करदर्शनम्। ओम चंद्रवशनी देवी पर्वत स्तन्वने विष्णुपत्नी नमस्तुभ्यं पाद स्पर्शं क्षमस्मये। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय।